सज्जयति सुरभिमासः इति समाप्तम्। रजनीषु विमलभानो करजालेन प्रकाशितं वीर धवलयति भुवनमण्डलमखिलं तव कीर्तिसन्ततिः सततम्। कस्यचित् राज्ञः एव वर्णनं स्तुतिः इष्यते। रजनीषु रात्रिकालेषु रात्रिषु रजनी नाम रात्रि रजनी रजनी ह्रस्व दीर्घान्ततया अस्ति। रजनीषु रजनीषु द्वयमपि साधु। रजनीषु विमलभानो रात्रिकालेषु चन्द्रस्य भानुः नाम द्वौ अर्थौ। भानुः नाम सूर्यः इति अर्थः अस्ति, भानुः नाम प्रकाशः किरणः इति अर्थः अस्ति कोशे। विमलभानो नाम चन्द्रस्य इत्यर्थः। विमलाः भानवः यस्य सः विमलभानुः चन्द्रः। शुभ्रभानुः इत्यर्थः। श्वेतवर्णीय प्रकाशवान् चन्द्रः तस्य करजालेन प्रकाशितं, करजालेन किरणसमूहेन प्रकाशितं विद्योतितं विराजितं अखिलं भुवनमण्डलम्, अखिलं भूमण्डलम्, समस्तः भूलोकः रात्रिकाले चन्द्रकरजालेन द्योतितं भवति, प्रकाशितं भवति। तादृशं भुवनमण्डलं तव कीर्तिसन्ततिः सततं धवलयति। तव कीर्तिसन्ततिः, तव कीर्तिराशिः, कीर्तिसमूहः, कीर्तिपरम्परा ईदृशं भुवनमण्डलं भूलोकं सततं धवलयति, सर्वदा एव धवलीकरोति। चन्द्रेण केवलं रात्रिकाले धवलीकृतम् एतद् भूमण्डलं तव कीर्तिः किं करोति? सततं धवलयति, अर्थात् दिवाकालेऽपि धवलीकरोति। चन्द्रस्य कान्तिः दिवाकाले न धवलीकरोति, केवलं रात्रिकाले धवलीकरोति। तव कीर्तिसन्ततिः किं करोति वीर इति सम्बोधनं। तव कीर्तिसन्ततिः, तव कीर्ति राशिः। सामान्यतः कविसमये कीर्तिः श्वेतवर्णीयः इति अस्ति। कीर्तेः वर्णः श्वेतवर्णः। कविसमयः पापं नाम अत्यन्तं कृष्णवर्णीयः, क्रोधः रक्तवर्णीयः। क्रोधस्य वर्णः नास्ति वस्तुतः, रक्तवर्णीयः। स्वभावः तथैव अस्ति। तेषां गुणमूलं परिशीलयामश्चेत् तमेव वर्णः सिद्ध्यति। सत्त्वगुणस्य वर्णः श्वेतवर्णः, रजोगुणस्य वर्णः रक्तवर्णः, तमोगुणस्य वर्णः कृष्णवर्णः। अर्थात् कृष्णवर्णस्य उत्पत्तिः तमोगुणः, श्वेतवर्णस्य उत्पत्तिः सत्त्वगुणः। सृष्टिस्वरूपमेव तथा अस्ति। सत्त्वगुणे श्वेतवर्णः न स्यात्, किन्तु सत्त्वगुणस्य अग्रिमरूपम् एव श्वेतवर्णः। यथा क्षीरमासीत् पूर्वं, परं दधि नवनीतं घृतम्, एवं रूपेण
सत्त्वेन अग्रिमम् अग्रिमं रूपं प्राप्नोति तद्वत् सत्त्वगुणः एव तथा रूपं प्राप्तः। सात्विकाः पदार्थाः इति लोके उच्यन्ते। सत्त्वगुणस्य एव अग्रिम रूपान्तराणि सात्विकपदार्थाः। राजसपदार्थाः अपि तथैव लोके। राजसपदार्थेषु अन्यतमः रक्तवर्णः। क्रोधः राजसः पदार्थः, तस्मात् तस्य रक्तवर्णः स्वीक्रियते। कीर्ति श्वेतवर्णीया इति कविसमयः। तव कीर्तिसन्ततिः इदम् अखिलं भुवनमण्डलं सततं धवलयति। चन्द्रेण तु एतत् कीदृशं जातं केवलं रात्रिकालेषु चन्द्रस्य करजालेन प्रकाशितम् इदं भुवनमण्डलं तव कीर्तिस्तु अहर्निशं धवलयति। रात्रिकाले दिवाकाले च धवलीकरोति। तर्हि किं सिद्धं जातं वर्णयति? अत्र कविप्रौढोक्तिसिद्धेन वस्तुना कीर्तिसन्ततेः चन्द्रकरजालात् अधिककालप्रकाशकत्वेन व्यतिरेकालङ्कारो व्यङ्ग्यः। अत्र वस्तु वाच्यस्तरे अस्ति। वाच्यार्थः व्यञ्जकः, अर्थशक्त्युद्भवध्वनौ वाच्यार्थः एव व्यञ्जकः। वाच्यार्थः अत्र वस्तुरूपेण अस्ति। वस्तु स्वतः सम्भवी नास्ति, कविप्रौढोक्तिसिद्धं वस्तु। यतोहि अस्य कीर्तिः भुवनमण्डलं धवलयति इति तु वस्तुस्थितौ नास्ति। ब्रह्मधार्मिक इत्यादि श्लोकस्थः अर्थः लोके सम्भवयोग्यः अस्ति, न सम्भवति इति वक्तुं न शक्यः। कदाचित् सम्भूतः स्यात् अथवा सम्भविष्यति, सम्भवेत्। किन्तु कीर्तिः धवलयति इति तु नास्ति। कविप्रौढोक्तिसिद्धः अयमर्थः। कविप्रौढोक्तिसिद्धेन वस्तुना वाच्यस्तरेऽपि वस्तु अस्ति, अलङ्कारः नास्ति। वस्तुना कीदृशः अर्थः व्यज्यते, ध्वन्यते? कीर्तिसन्ततेः चन्द्रकरजालात् अधिककालप्रकाशकत्वेन अस्य कीर्तिसन्ततिः नृपतेः कीर्तिराशिः यः अस्ति तस्य चन्द्रकरापेक्षया अधिककालपर्यन्तं प्रकाशकत्वसामर्थ्यम् अस्ति। चन्द्रकरजालस्यापि तावत् सामर्थ्यं नास्ति। अस्य कीर्तिराशेः तावत् दीर्घकालपर्यन्तं लोकप्रकाशनसामर्थ्यम् अस्ति। तर्हि चन्द्रकलजालापेक्षया अस्य कीर्तिसन्ततेः प्रकाशनसामर्थ्यम् अधिकम्। तर्हि उपमेयापेक्षया न उपमानापेक्षया उपमेयस्य गुणाधिक्यं वर्णितम्। उल्टा जातम्। चन्द्रादपि मुखं सुन्दरम् इत्येव जातम्। व्यतिरेकालङ्कारः व्यङ्ग्यः। चन्द्रस्य प्रकाशस्तु केवलं रात्रिकाले भूमण्डलं प्रकाशयेत्। तव कीर्तिराशिस्तु दिवाकाले रात्रिकाले च प्रकाशयति इति वाच्यस्तरीय अर्थवर्णनेन चन्द्रकरजालापेक्षया तव कीर्तिसन्ततेः धवलीकरणसामर्थ्यम् अधिकम्, प्रकाशनसामर्थ्यम् अधिकमस्ति। वस्तुतः कीर्तिसन्ततिः उपमेय उपमेयपदार्थस्य न्यूनगुणत्वम्।
मुखादिवत् अधिकगुणत्वं चन्द्रादीनां भवेत्। इदानीं कविः उल्टा वर्णितवान्। चन्द्रकरजालस्य एव न्यूनगुणत्वं जातं व्यङ्ग्यस्तरे, वाच्यस्तरे न, व्यङ्ग्यस्तरे तथा दृश्यते। व्यङ्ग्यार्थः तथा दिवाकाले अस्य रात्रिकाले केवलं रात्रिकाले चन्द्रप्रकाशः भूमण्डलं धवलयति। अस्य वीरस्य कीर्तिराशिस्तु दिवाकाले रात्रिकाले च भूमण्डलं धवलयति इत्यनेन अस्य एव सामर्थ्यं बहु दृश्यते। कीर्तिराशेः एव धवलीकरणसामर्थ्यं बहु दृश्यते इति व्यङ्ग्यार्थः। कविप्रौढोक्तिसिद्धेन अलङ्कारध्वनिः, कविप्रौढोक्तिसिद्धेन वस्तुना अलङ्कारध्वनिः। दशाननकिरीटेभ्यस्तत्क्षणं राक्षसश्रियः मणिव्याजेन पर्यस्ताः पृथिव्याम् अश्रुबिन्दवः। दशाननकिरीटेभ्यः तत्क्षणं राक्षसश्रियः मणिव्याजेन पर्यस्ताः पृथिव्याम् अश्रुबिन्दवः। अयं श्लोकः पूर्वस्मिन् वर्षे आसीत्। श्रीरामस्य जन्मनः वर्णनम्। रघुवंशस्य दशमसर्गे। तत्क्षणं नाम श्रीरामस्य जन्म यदा जातं तदा एव दशाननकिरीटेभ्यः राक्षसश्रियः अश्रुबिन्दवः मणिव्याजेन पृथिव्यां पर्यस्ताः। राक्षसश्रियः राक्षसलक्ष्म्याः अश्रुबिन्दवः अश्रुजलकणाः दशाननकिरीटेभ्यः रावणस्य किरीटेभ्यः। रावणस्य दश सन्ति खलु किरीटाः, तस्मात् किरीटेभ्यः सामान्यानां चेत् किरीटात् इति वक्तव्यं, किरीटेभ्यः इति भवति। दशाननः, दशानन इति शब्देव तावत् सामर्थ्यमस्ति, किरीटानि सन्ति अस्य इति। किन्तु एकस्मिन् शिरसि धारयति चेत् एकमेव किरीटमिति भवेत्, किन्तु सः सर्वत्र धारयेत् प्रायः, सर्वासु मूर्धसु धारणं कृतवान्। दशाननकिरीटेभ्यः रावणस्य किरीटतः अश्रुबिन्दवः रावणस्य किरीटतः मणिव्याजेन पर्यस्ताः। मणिरूपेण, मणिछद्मना, मणिच्छलेन पर्यस्ताः पृथिव्यां पर्यस्ताः, पृथिव्यां पतिताः, गलिताः। अर्थात् रामस्य जन्म यदा जातं तदा रावणस्य किरीटात् मणयः पतिताः भूमौ। वस्तुतः घटना तथा अस्ति, कथञ्चित् पतिताः। इदानीं तद्दृश्यम् एवं वर्णितवान् कवि। मणिरूपेण राक्षसश्रियः अश्रुबिन्दवः एव पतिताः। मणिरूपेण सामान्यानाम् अवलोकने मणिपातः, वस्तुतस्तु अश्रुपातः इत्यर्थः। अत्र
कथम् एषः अर्थं प्रदर्शयति अत्र कविप्रवणोक्तिसिद्धेन अपन्नुत्यलङ्कारेण भविष्यद्राक्षसश्रीविनाशरूपं वस्तु व्यज्यते सत्यम् अपन्नवालङ्कारः इत्यस्ति अपन्नवालङ्कारः नाम आरोपार्थो धर्मनिम्नः लक्षणे उच्यते कस्यचित् पदार्थस्य कश्चन धर्मः भवति अग्नेः ज्वलनम् इत्यादि धर्माः भवन्ति तस्य निम्नः क्रियते अर्थात् निराकरणं क्रियते तिरस्कारः क्रियते अपन्नवः नाम तिरस्कारः निराकरणम् इत्यर्थः अपन्नुति तथा निराकरणं क्रियते किमर्थम् अन्यधर्मस्य आरोपार्थं सिद्धस्य प्राक् सिद्धस्य धर्मस्य निम्नः निराकरणं क्रियते आरोपार्थः अन्यधर्मस्य आरोपार्थं क्रियते उदाहरणमेवमस्ति नायं सुधांशुः किं तर्हि व्योमगङ्गासरोरुहम् अयं न चन्द्रः चन्द्रमवलोक्य एव कविना उच्यते अयं न चन्द्रः चन्द्रः न भवति किं तर्हि व्योमगङ्गासरोरुहम् आकाशगङ्गायाः कमलम् ततः चन्द्र एव चन्द्रमवलोक्यते इति भवद्भिः चन्द्रः इत्युच्यते वा न चन्द्रः आकाशगङ्गायाम् उत्पन्नम् इदं पद्मम् श्वेतकमलम् तात् चन्द्रे चन्द्रत्वस्य निह्नमं कृतवान् तिरस्कारं कृतवान् किमर्थं कमलत्वम् आरोपयति कमलत्वारोपार्थः धर्म निम्नमः अपन्नुत्यलङ्कारः अपन्नवालङ्कारः एवं शब्दैः उच्यते अपन्नुतिः अपन्नवः सः एव अलङ्कारः अत्र वाच्यस्तरे अस्ति कथमस्ति यथा तत्र नायं चन्द्रः इत्युक्तं नायं चन्द्रः किं तर्हि व्योमगङ्गासरोरुहम् इति उक्तवान् तथा एव वस्तुतः रावणस्य किरीटतः मणयः पतिताः रत्नानि गलितानि कालिदासः कथयति रत्नानि न रत्नानि रत्नरूपेण स्थिताः राक्षसश्रियः अश्रुबिन्दवः निम्नमं कृतवान् खलु मणिना मणित्वं निम्नुत्य राक्षसश्री अश्रुबिन्दुत्वम् आरोपयति चन्द्रे चन्द्रत्वं निराकृत्य पद्मत्वं पूर्वं यथा आरोपितः तथा अत्र मणेः मणित्वं तिरस्कृत्य राक्षसश्री अश्रुबिन्दुत्वम् आरोपितमस्ति मणिव्याजेन मणिरूपेण पर्यस्ताः राक्षसश्रियः अश्रुकणाः एते न मणयः इत्येव
तन्नवालङ्कारः वाच्यस्तरे अस्ति। कविप्रौढोक्तिसिद्धेन अपन्मुत्यलङ्कारेण कविप्रौढोक्तिसिद्ध एव वस्तुस्थितयुक्तं सम्भवति वा न भवति। रामस्य जन्मजातं मणयः गलिताः इत्युक्त्या, किन्तु अश्रुरूपेण मणयः अश्रुबिन्दवः रावणस्य मणिरूपेण पतिताः न भवति। कविप्रौढोक्तिसिद्ध, कविकल्पना सम्पादितः तादृशेन अपन्मुत्यलङ्काररूपेण वाच्यार्थेन भविष्यद्राक्षसश्रीविनाशरूपं वस्तु विद्यते। भविष्यत् अग्रिमकाले सम्भविष्यत् राक्षसश्रीविनाशरूपं वस्तु। राक्षसानां समग्रा श्रीः सम्पत् लक्ष्मी नश्यति इत्येवं रूपं वस्तु विद्यते। तो हि रामस्य जन्मजातं राक्षसलक्ष्म्याः अश्रुबिन्दवः रावणस्य किरीटस्य मणिरूपेण भूमौ पतिताः। किरीटात् मणिपातः राक्षसश्री अश्रुबिन्दुपातः इति कल्पयति। राक्षसश्रीः अश्रुबिन्दुपातः इति वर्णनेन राक्षसश्री रामस्य जन्मसमकाले एव रोदनमग्ना जाता, रुदती अस्ति। किमर्थम्? मां हनिष्यति अयमेव अग्रे, परिहारः अपि नास्ति अस्य, अत एव रोदनम्। जीवनं मम समाप्तम् इति राक्षसश्रीः रोदिति। कविप्रौढोक्तिसिद्धेन आपन्मुत्यलङ्कारेण वाच्यरूपेण इत्यर्थः। भविष्यद् राक्षसश्रीविनाशरूपं वस्तु विद्यते। धम्मिल्ले नवमल्लिकासमुदयो हस्ते सिताम्भोरुहम् हारः कण्ठतटे पयोधरयुगे श्रीखण्डलेपो घनः। एकोऽपि त्रिकलिङ्गभूमि तिलक त्वत्कीर्तिराशिर्ययौ नानामण्डनतां पुरन्दरपुरी वामभ्रुवां विग्रहे। त्रिकलिङ्गभूमि तिलक। पूर्वकाले वङ्गदेशस्य कश्चित् भागः, उत्कलप्रदेशः, पुनः आन्ध्रप्रदेशस्य उपरितनभागः, एतद् भागत्रयं स्वीकृत्य त्रिकलिङ्गभूभागः इति व्यवहारः आसीत्। तत्प्रदेशीयः राजा त्रिकलिङ्गभूमितिलकः। कलिङ्गदेशः नाम उत्कलदेशः। त्रिकलिङ्गभूमितिलक, किन्तु बार्डर् मध्ये किञ्चित् वङ्गप्रदेशमपि स्वीकृत्य आन्ध्रप्रदेशस्य कञ्चन भागं स्वीकृत्य त्रिकलिङ्गभूमिप्रदेशः इति व्यवहरन्ति स्म। तं कञ्चित् कश्चन कविः तं वर्णयति। त्रिकलिङ्गभूपति कः इति न ज्ञायते। त्रिकलिङ्गभूपः तस्य कीर्तिराशि, नाना कीर्तयः सन्ति अस्य। युद्धे किमपि महात्मा कार्यं कृतवान्, तस्मात् कीर्तिः सम्पादिता। अयं दानवीरः अस्ति, तस्मात् कीर्तिः सम्पादिता अस्ति। अस्य महत् पाण्डित्यमस्ति, तस्मात् कीर्तिः सम्पादिता। सज्जनः अयं,
तस्मात् कीर्तिः सम्पादिता। धार्मिककार्याणि बहूनि करोति ततः कीर्तिं सम्पादिता। सत्यभाषी अस्ति ततः कीर्तिं सम्पादिता। नानाकीर्तयः कीर्तिराशि। अन्यथा राशिः न भवति, समूहः न भवति। राशित्वं नानात्वे सति भवति। त्वत्कीर्तिराशिः त्रिकलिंगभूमि तिलक अत्र त्रिकलिंग इत्यस्य अर्थं तैलङ्गदेशभूषणम् इति। तथापि अत्र मया उक्तम् अपि इतिहासे अस्ति। त्रिकलिंगभूप्रदेशः तैलङ्गदेशः इति लिखितवान्। भूत्रयमिति कृतं वा? तथा वक्तव्यम्। तेलङ्गाणा इति आन्ध्रप्रदेशस्य उपरितनभागः अस्ति। तेलङ्गाणा जगन्नाथपण्डितः तत्प्रदेशे, आन्ध्रप्रदेशस्य उपरितनभागः तदेव फलति। मया उक्तमेव फलति। ऐतिहासिकग्रन्थेषु तथैव अस्ति। त्वत्कीर्तिराशिः पुरन्दरपुरी वामब्रुवां विग्रहे नानामण्डनतां ययौ। पुरन्दरपुरी नाम अमरावती, स्वर्गलोकस्य राजधानी। पुरन्दरस्य पुरी भवति। पुरन्दरः इन्द्रः, तस्य पुरी पुरप्रदेशः। तत्रत्याः वामब्रुवः, वामब्रुवः नाम सुन्दरीयः इत्यर्थः। सुन्दरीयः, सुन्दरस्त्रियः। तासां विग्रहे, देहे, शरीरे तव कीर्तिराशिः नानामण्डनतां ययौ। नानाभूषणत्वं प्रापत्। नानाभूषणरूपेण स्थिता तव कीर्तिराशिः, तव कीर्तिः। तव कीर्तिः एव पुरन्दरपुरे सुन्दरस्त्रीणां शरीरेषु नानाभूषणरूपेण स्थिता। तर्हि किं किं भूषणं तत्र आसीत्? तत् किं भूषणरूपेण, किं भूषणरूपेण कीर्तिराशिः स्थितः पुरन्दरस्त्रीणां विग्रहेषु, शरीरेषु? धम्मिल्ले नवमल्लिका समुदयः। धम्मिल्लः नाम केशराशि। धम्मिल्ले केशराशौ नवमल्लिका समुदयः। नूतन मल्लिका पुष्पराशिरूपः। मल्लिका समुदयः नाम मल्लिका समूहः। केशे मल्लिका रूपेण, मल्लिका मालां धारयन्ति खलु केशे, स्त्रियः धारयन्ति मल्लिका मालां धारयन्ति। तस्मात् केशे मल्लिका माल्यरूपेण स्थिता तव कीर्ति। हस्ते सिताम्भोरुहम्। हस्ते सितकमलं, श्वेतकमलं तव कीर्तिराशि। तासां हस्ते तव कीर्तिराशिः श्वेतकमलरूपेण स्थिता। सितं नाम श्वेतम्, अम्भोरुहं नाम कमलम्। सिताम्भोरुहं श्वेतकमलं हस्ते। श्वेतकमलं धारयन्ति स्म। पूर्वकाले भूलोकस्त्रियः अपि श्वेतकमलं धारयन्ति स्म। यासां स्त्रीणां कार्यं नास्ति, एवं धरति। विनोदार्थम् इति कार्यं नास्ति। कार्यमस्ति चेत्
धारणार्थं तत्र कालः न भवति। भोगी स्त्रियः तथा कुर्वन्ति स्म प्रायः। असूर्यं पश्याः राजदारा इति उच्यते खलु। सूर्यमेव न पश्यन्ति, सर्वदा एव गृहस्य अन्तः एव सर्वा व्यवस्था वर्तते, तत्रैव वर्तन्ते स्म। असूर्यं पश्याः राजदारा, सूर्यमेव न पश्यन्ति। प्रियंका गांधी इत्यादि सन्ति, सूर्यमेव न पश्यन्ति। कार्यं नास्ति, किमपि कार्यं नास्ति, 100% किमपि कार्यं नास्ति। अम्भोरुहं गृह्णाति। स्वर्गलोकस्त्रियः अपि तादृशः, कार्यं नास्ति, यदिच्छति तत् सिद्ध्यति। इदानीं ऑरेंज जूस पेयम्, ऑरेंज जूस आगच्छति, पिबति, समाप्तं। फलम् आनीय तत् एवं कृत्वा पेस्ट् कृत्वा एवं किमपि तत्र कार्यं नास्ति। स्वर्गलोके अस्मात् हस्ते पद्मग्रहणं शक्यते, सीताम्भोरुहं हस्ते, हारः कण्ठतटे, तत्र कण्ठभागे हारः, तव कीर्तिराशिः एव हारः तत्र। पयोधरयुगे श्रीखण्डलेपो घनः, स्तनद्वये घनः श्रीखण्डलेपः। श्रीखण्डः नाम चन्दन, चन्दनलेपः, श्रीखण्डलेपः पयोधरद्वये, स्तनद्वये। एकोपि तत्कीर्तिराशिः पुरन्दरपुरी वामब्रुवां विग्रहे नानामण्डलतां ययौ। एकः अपि कीर्तिराशिः, तर्हि अस्य कीर्तिराशयः बहवः सन्ति। एकैकः अपि कीर्तिराशिः एकैकमण्डलत्वं प्राप्तवान् अस्ति पुरन्दरपुरी वामब्रुवां शरीरे। वामभ्रूः इति वामशब्दस्य द्वौ अर्थौ, वक्रः इत्यर्थः, वामः सुन्दरः इत्यर्थः। वामोरु, वामाक्षी इत्यादिषु सुन्दरार्थे वामशब्दप्रयोगः, वक्रशब्दः अपि सुन्दरार्थे प्रयुज्यते। वक्रोक्तिजीवितं कुन्तकस्य साहित्यशास्त्रग्रन्थः अस्ति। अर्थात लोकसामान्यव्यवहारः यथा अस्ति, लोकसामान्यव्यवहारे यादृशवाग्विन्यासः अस्ति, ततः विलक्षणरीत्या वाग्विन्यासः कविभिः क्रियते। वक्रता, मुखं सुन्दरमस्ति इति न उच्यते, मुखं चन्द्रैव अस्ति इति मार्गान्तरेण उच्यते, तत् वक्रता। सुन्दरापर्यायरूपेण वक्रशब्दप्रयोगः भवति, वक्रोक्तिः। वक्रत्वमेव वामत्वम्। तस्मिन् शब्दे एव तत् उपेक्षते। उपेक्षा नाम पूर्वकाले वस्तुतः समीपतः सम्यगवलोकनम् इत्यर्थः अस्ति। उप इत्युपसर्गस्यापि सामीप्यमर्थः, उपगच्छति। उपईक्षा, ईक्षा नाम वीक्षणम्, उपेक्षा समीपतः सम्यगवलोकनम्, यत्किञ्चित् वस्तु स्वीकृत्य कीदृशमस्ति एतत् इति सम्यगवलोकनम्, उपेक्षा। अस्मिन् काले उपेक्षा शब्दस्य कोऽर्थः अस्ति? निग्लेक्ट्, उपेक्षा। अत्र अस्मिन्नर्थे एषः शब्दः प्रयुक्तः किं कारणमस्ति? अत्यन्तं समीपे एवं गृह्णाति चेत् एतत् सम्यक् नास्ति, वस्तुस्थितिं द्रष्टुं न पारयति, त्यजति, निग्लेक्ट् करोति।
अत्यन्तं समीपे एवं चक्षुषाः समीपे स्थापयति चेत् दर्शनं न भवति, दर्शनं न भवति चेत् नेग्लिजिबल् एतत् इति गणयित्वा पाठ्यते उपेक्षा। उपेक्षाशब्दः पूर्वं तथापि सम्प्रति एवं जातः। उपेक्षा तस्मिन् अर्थे उदासीनता औदासीन्यम् एवं प्रयुज्यते। औदासीन्यम् उपेक्षा। अपेक्षा नाम इच्छा इत्यस्मिन् अर्थे प्रयोगः जातः। अपेक्षा वेटिंग अपेक्षा इति वा? एवं भवति देशभाषासु अन्यान्यरूपेण भवति। अवसरः नाम अवकाशः, प्रसङ्गः, चान्स् इत्यर्थः संस्कृते। तेलुगुभाषायाम् आवश्यकता इत्यर्थः अवसरः। कन्नडभाषायां शीघ्रता, त्वरा इत्यर्थः अवसरः। अवकाशः। एवं संस्कृतशब्दः अन्यान्यरूपेण प्रयुज्यते। भयङ्करादिशब्दाः तथा भयजनकः इति न अर्थः। अन्यभाषासु भयङ्करशब्दः प्रयुज्यते चेत् भयजनक एव इति विवक्षा नास्ति तत्र। किञ्चित् बृहत्, अद्भुतं, विलक्षणं, सुन्दरम् एवमर्थः। एवं शब्दः विविधरूपेण दृश्यते। व्यभिचरिताः शब्दाः। पुरन्दरपुरी वामब्रुवां। वामब्रुवां नाम सुन्दरभ्रूमतीनां, सुन्दरभ्रूयुक्तानां स्त्रियां विग्रहे शरीरे नानामण्डनत्वं, मण्डनं नाम भूषणं, नानामण्डनत्वं ययौ प्राप्तवान्। तव कीर्तिराशिः, भूलोकस्थः तव कीर्तिराशिः स्वर्गलोकं व्याप्य तत्र वामभ्रुवां विग्रहेषु नानामण्डनरूपेण स्थितः। अत्र कविप्रौढोक्तिसिद्धेन रूपकालङ्कारेण भूमिष्ठोऽपि स्वर्गस्थानाम् उपकारं करोषि इति विभावनालङ्कारो युज्यते। अत्र कविप्रौढोक्तिसिद्धः रूपकालङ्कारः वाच्यस्तरे अस्ति। रूपकालङ्कारः अभेदवर्णनात्मकः अस्ति। मुखं चन्द्रः, पादकमलं, हृदयकमलं, सिंहो मानवः, अग्निर्मानवः, एवं लोके प्रयुज्यते खलु रूपकम्। उपमानोपमेयोः अभेदवर्णनं रूपकम् इति उच्यते। सादृश्यवर्णनम् उपमा।
अभेदवर्णनं रूपकम्। अग्निः माणवकः, अयं माणवकः अग्निः, इदं मुखं चन्द्रः। अभेदवर्णनमस्ति। मुखचन्द्रयोः भेदः अपास्तः। हृदयं कमलं, हृदयकमलं, करकमलं, पादकमलं, पादपद्मम्, एवं नाना पदानि प्रयुज्यन्ते। रूपकालङ्कारः एव अस्ति। अत्र वाच्यस्तरे रूपकालङ्कारः अस्ति इति कथयति अयं सत्यं। वाच्यस्तरे रूपकालङ्कारः तव कीर्तिराशिः वामब्रुवां धम्मिल्ले नवमल्लिकासमुदयः। रूपकाणि तु नाना सन्ति। जगन्नाथपण्डितः उक्तवान्, सादृश्यम् अवलम्ब्य शब्दात् निश्चीयमानाभेदः रूपकम्। शब्दात् निश्चीयते सत्यं, तथा दृश्यते अत्र। त्वत्कीर्तिराशिः अस्ति। यथा अस्माभिः मुखं चन्द्रः किन्तु अत्र कीर्तिराशिः अस्ति। धम्मिल्ले केशे मल्लिकासमुदयः, नवमल्लिकासमुदयः। केशभागे मल्लिकापुष्पराशिः तव कीर्ति। रूपकमेव खलु, मुखं चन्द्रः इति वत्। कीर्तिराशिः मल्लिकासमुदयः। ये किञ्चित् एड् कृतवान् तत् भिन्नं, बहिर्भूतं तत् अलङ्कारः। धम्मिल्ले नवमल्लिकासमुदयः, हस्ते सिताम्भोरुहं तव कीर्तिराशिः सिताम्भोरुहम्। रूपकमेव। एवमेव अग्रे गच्छति। कण्ठतटे हारः तव कीर्तिराशिः तासां कण्ठतटे हारः। पयोधरयुगे घनः, घनः नाम अत्यन्तमेव दृढतया, गाढतया, बहु थिक्। श्रीखण्डलेपः, चन्दनलेपः, तव कीर्तिराशिः एव चन्दनलेपः। रूपकालङ्कारः अस्ति। तो कीर्तिराशिः भूलोकस्थः अयं राजः। सः उत्तमं कार्यं कृत्वा कीर्तिराशिं सम्पादितवान् स्यात्, तत् न सम्भवति इति न उच्यते अस्माभिः। किन्तु कीर्तिराशिः कश्चित् स्वर्गलोकं गत्वा तत्रत्यानां स्त्रीणां देहेषु नानामण्डनरूपेण तिष्ठति इति तत् लोके न सम्भवति, वस्तुस्थितौ न भवति। काल्पनिकः अर्थः, कविप्रतिभा औचित्यात् सिद्धः अयमर्थः। कविप्रौढोक्तिसिद्धः। कविप्रौढोक्तिसिद्धः वाच्यार्थः किं रूपः? रूपकालङ्काररूपः। तस्मात् कथयति कविप्रौढोक्तिसिद्धेन रूपकालङ्कारेण। अलङ्कार एव ध्वन्यते, वस्तु न ध्वन्यते, अलङ्कार एव ध्वन्यते। कः अलङ्कारः? विभावनालङ्कारः। विभावनालङ्कारः ध्वन्यते। तस्य रूपं कीदृशं? भूमिष्ठोऽपि स्वर्गस्थानाम् उपकारं करोषि।
भूमिष्ठः भूमौ स्थितः किन्तु स्वर्गस्थानापि साहाय्यं करोति। किं साहाय्यं तत्? मण्डनं पृथक् पृथक् प्रत्यहं धारणीयमिति नास्ति। प्रातः उत्थाय स्नानादिकं कृत्वा तिष्ठति चेत् कीर्ति आगच्छति एवम् आगच्छति, एवं तिष्ठति। मेकअप इत्यादिकं पुनः कर्तव्यम् इति नास्ति, बहु हेल्प् करोति। अतः मेकअप कर्तुं घण्टाद्वयम् आवश्यकं, बहु टैम् वेस्ट् कुर्वन्ति। पुरुषाणाम् एवं न भवति। पुरुषाणां चप्पल् धारणवत् वस्त्रधारणमपि भवति शीघ्रमेव। स्त्रीणां घण्टात्रयम् बहु साहाय्यं करोति, बहु टैम् सेव् भवति, बहु साहाय्यम्। भूमिष्ठोऽपि स्वर्गस्थानाम् उपकारं करोषि। विभावना विनापि स्यात् कारणं कार्यजन्म चेत् इति तस्य अलङ्कारस्य लक्षणम्। कारणं विनापि कार्यस्य जन्म। कारणं नास्ति, कार्यं तु दृश्यते। स्वर्गलोकस्थाः स्त्रियः किमपि हेल्प् न कृतवन्तः अस्य कृते, राज्ञः कृते, अथापि एषः साहाय्यं करोति। कारणं विनापि कार्यं करोति। विभावनालङ्काररूपी खलु व्यङ्ग्यार्थः। विभावना विनापि स्यात् कारणं कार्यजन्म चेत्। विनापि कारणं कार्यजन्म अस्ति चेत् विभावनालङ्कारः। अत्र तथा अस्ति व्यङ्ग्यस्तरे। भूमिष्ठः ताभिः स्त्रीभिः सार्धमस्य तथा कश्चित् सम्बन्धः नास्ति, साहाय्यं न प्राप्तः। इन्द्रं प्रति किमपि करोति चेत् किमपि स्यात् इति वक्तुं शक्यते। स्वर्गलोकस्त्रियः किमपि साहाय्यम् अप्राप्य एव साहाय्यं करोति। कारणं विनापि कार्यजन्म अस्ति। व्यङ्ग्यस्तरी तथा लक्षणं सङ्गच्छते। विभावनालङ्कारः कविप्रौढोक्तिसिद्धेन अलङ्कारेण अलङ्कारध्वनिः। कविप्रौढोक्तिसिद्धेन अलङ्कारेण अलङ्कारध्वनिः। रूपकालङ्काररूपी वाच्यार्थः अस्ति, स च कविप्रौढोक्तिसिद्धः। सः अर्थः भूमिष्ठोऽपि स्वर्गस्थानां साहाय्यं करोषि इत्याकारकम् अर्थं व्यञ्जयति। सोऽपि अलङ्काररूपी। अलङ्कारस्तु यः कश्चन स्यात्, उत्प्रेक्षा श्लेषः, कोऽपि अलङ्कारः एष एव स्यादिति नास्ति नियमः। अलङ्कारात् अलङ्कारध्वनिः। विभावनालङ्कारो व्यज्यते।